ॐ नमो नारायणाय भगवते वासुदेवाय। नृसिंह द्वादशनामस्तोत्रम्। प्रथमं तु महाज्वालो द्वितीयं तु उग्रकेसरी तृतीयं वज्रदंष्ट्रं च चतुर्थं तु विशारदः पञ्चमं नारसिंहश्च षष्ठं कश्यपमर्दनः सप्तमो यातु हन्ता च अष्टमो देववल्लभः नवमं प्रह्लादवरदो दशमः अनन्तहस्तकः एकादशो महारुद्रो द्वादशो दारुणस्तदा द्वादशैतानि नामानि नृसिंहश्च महात्मनः। मन्त्रराज इति ज्ञातं सर्वपापविनाशनं क्षयापस्मारकुष्ठादि तापज्वरनिवारणं राजद्वारे महाघोरे संग्रामे च जलान्तरे गिरिगह्वर अरण्ये व्याघ्रचोरामयाधिषु रणे च मरणे चैव शमदं परमं शुभं शतमावर्तयेद्यस्तु मुच्यते व्याधिबन्धनात् आवर्तयन्तः सहस्रतु लभते वाञ्छितं फलम्। ॐ नमो नारायणाय भगवते वासुदेवाय।